धैर्यं यस्य पिता क्षमा च जननी शान्तिश्चिरं गेहिनी। सत्यं मित्रमिदं दया च भगिनी भ्राता मनः संयमः। शय्या भूमितलं दिशोऽपि वसनं ज्ञानामृतं भोजनम्। ह्येते यस्य कुटुम्बिनो वद सखे कस्मात् भयं योगिनः। भर्तृहरिविलिखितेन योगिनः स्वभावख्यापनेन सह सर्वेषां हितं स्वास्थ्यं च कामयमानाः पुनः प्रारभामहे वयं वार्तावल्याः प्रत्यग्राङ्कम्। तावत् एष नारायणदत्तः अहं वन्दे स्वीयान् सर्वप्रियप्रेक्षकान्। शौर्य धृति भावादिभिः समन्वितेभ्यः प्रिय दर्शकेभ्यः प्रणतयः सन्तु एतस्याः दीप्तेः अपि। दर्शकाः जानीमः एव वयं यत् मानव जीवने क्रियाशीलतायाः आधारः इच्छाशक्त्यां भवति निहितः इति। सत्यं दृढेच्छाशक्तिसम्पन्नः मानवः स्वलक्ष्यं प्रति अविचलः सन् भवति उन्मुखः। अत एव प्रतिकूलपरिस्थितिषु अपि सः दरीदृष्टः भवति, सर्वतः अचलः एव। आम्, इच्छाशक्तेः ईदृशमेव प्रबलताख्यापक भावम् इतोपि सुष्ठुतया प्रतिपादयति अद्यतनं सुभाषितम्। नात्मानमवमन्येत पूर्वाभिरसमृद्धिभिः आमृत्योः श्रियमन्वेक्षेन्नैनां मन्येत दुर्लभाम्। अपने अतीत की निर्धनता से स्वयं को असमर्थ या अपमानित न समझते हुए समृद्धि या सामर्थ्य प्राप्ति के लिए प्रयत्नशील रहना चाहिए। वस्तुतः समृद्धि या सामर्थ्य प्राप्ति को अपनी अदम्य इच्छा शक्ति के कारण मृत्यु पर्यंत कभी भी दुर्लभ नहीं समझा जाना चाहिए। One should never get disheartened or feel humiliated by one's poverty. Rather, one must continue to strive for attaining capabilities for future wealth. साधुक्तम् यावत् जीवनं तावद् आत्मानं प्रयत्नपरं कर्तुं शीलः एव नूनं सर्वैः प्रशंसनीयः इति तु ध्रुवम्। प्रशंसनीयाः तु ते अपि ये स्वस्वोपलब्धीनां सीमां प्रवर्धयितुं यतन्ते। नाम अनवरतचेष्टाद्वारा तु किं किं न साधयितुं शक्नुमः वयम्। आम्, अनवरतप्रयासैः एव वयं सङ्कलयामः देशविदेशगताः प्रमुखाः वार्ताः अपि। तर्हि अधुना यथाक्रमं प्रस्तुमः एतत् साप्ताहिकीः प्रवाहि वार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना गुजरातस्य त्रिदिवसीया यात्रा विहिता। तत्र तेन विभिन्नेषु कार्यक्रमेषु भागः गृहीतः। एतत् समेत्य गान्धीनगरे वैश्विकायुष निवेश नवाचार सम्मेलने आदिजाति महासम्मेलने अपि स्वीयोपस्थित्या सहैव विभिन्नानां विकास परियोजनानां लोकार्पण शिलान्यासादिकं प्रधानमन्त्रिणा सम्पादितम्। ब्रिटेन देशस्य प्रधानमन्त्रिणा बोरिस जॉनसन इत्येतेन भारतस्य द्विदिवसीया यात्रा विहिता। स्वीय समकक्षेण सह प्रधानमन्त्री नरेन्द्र मोदी शुक्रवासरे रक्षा व्यापार स्वच्छोर्जादि क्षेत्रेषु परस्पर सहयोगं प्रवर्धयितुं चर्चितवान्। प्रधानमन्त्री नरेन्द्र मोदी रक्तदुर्गीये परिसरे श्री गुरु तेग बहादुर वर्याणां 400तमं प्रकाशपर्व समर्पिते समागमे तेभ्यः नमनाञ्जलिं समर्पितवान्। प्रधानमन्त्री अत्र उक्तवान् यत् अहं प्रसीदामि यत् अद्य अस्माकं देशः पूर्णनिष्ठया अस्मद्गुरूणाम् आदर्शानुगुणम् अग्रे वर्धते। रक्तदुर्ग परिसरे आयोजिते द्विदिवसीये गुरुपर्वावसरे प्रधानमन्त्री एतदपि अध्यर्थितवान् यत् अस्माभिः तादृशं भारतं निर्मातव्यं यदीय सामर्थ्यं जगत् परिपश्येत् यच्च विश्वं नूतन शिखरं प्रापयेत्। भारत यात्रार्थम् आगतः विश्व स्वास्थ्य संघटनस्य महानिदेशकः डॉक्टर टेड्रोस अदनोम गेब्रेयेसस् इत्येषः प्रधानमन्त्री मोदिना सह मिलितवान्। सः भारतस्य भूरि प्रशंसां कृतवान्, भारतं प्रति स्वीय विशेषात्मीयतां च प्रतिपादितवान्। ततः तेन एतदपि उक्तं यत् मया भारतात् पारम्परिकौषधविषये अवगतम्। गृहमन्त्रिणा अमितशाहेन मध्यप्रदेशस्य वन समिति सम्मेलनस्य उद्घाटनं कृतम्। तेन प्रोक्तं यत् प्रदेशे राजस्व ग्राम निर्माणं बृहन् निर्णयस्वरूपम्। तत्र अखिल भारतीय आरक्षि विज्ञान सम्मेलने आरक्षिबल सम्मुखं सः उक्तवान् यत् आरक्षिदलानि आधुनिकानि प्रौद्योगिकी क्षेत्रे च प्रबुद्धानि अपि भवेयुः। रक्षामन्त्री राजनाथ सिंह निवेशकाकर्षण स्वरूपम् उद्दिश्यं निध्याय नवदिल्ल्यां डेफ कनेक्ट इत्येतस्य कार्यक्रमस्य द्वितीय चरणस्य उद्घाटनं कृतवान्।
सः उक्तवान् यत् तीव्रगत्या परिवर्तमानायां वैश्विकव्यवस्थायां स्वदृढता सम्पादनात् अतिरिच्य अन्यः कश्चिदपि विकल्पः नास्ति। रक्षाक्षेत्रे हि आत्मनिर्भरताम् आसादयितुम् अपि रक्षामन्त्री सहैव सबलं प्रतिपादितवान्। जम्मूकश्मीरे सुरक्षाबलानाम् आतङ्कवादिनां च मध्ये जातः वारद्वयं संघर्षः। एतस्मिन् हि संघर्षे 6 आतङ्किनः मारिताः, परं केन्द्रीयारक्षितारक्षिबलस्य एकः सैनिकः हुतिङ्गतः, 6 सुरक्षाकर्मिणः च व्रणिताः अपि। साम्प्रतं गभीरम् आतङ्क्यन्वेषणाभियानं तत्र अनुवर्तमानम् अस्ति। रूससेनाद्वारा मासद्वयस्य अतिक्रमणात् परं मारियुपोल इत्याख्ये नगरे अन्ततः पूर्णतः रूसनियन्त्रणम्। मारियुपोल इत्येतस्य महापौरेण एकस्यां निर्माणशालायाम् उपस्थितान् नागरिकान् सैनिकान् च ससुरक्षं मोचयितुं याचना कृता। यूक्रेनद्वारा एतन्मध्ये आत्मरक्षार्थं वैश्विकसमुदायम् उद्दिश्य प्रबलशस्त्राणि याच्यन्ते। दर्शकाः, यथा प्रवाहमयं वार्ता जगत् अस्मान् परिबोधयति जागतिक घटनाक्रम विषये, तथैव जगति सर्वत्र प्रवाहमयी सनातनी संस्कृत भाषा सर्वेभ्यः संदर्शयति कल्याणमार्गम्। समीचीनम् उक्तवती भवती, किन्तु एषा सार्वभौमिकी भाषा न केवलम् अत्याधुनिकेभ्यः भारतीयेभ्यः एव अपितु आम न केवलं सकल भारतीयेभ्यः एव अपितु वैदेशिकेभ्यः अपि सर्वदा सर्वथा च आकर्षणकरी सिद्ध्यति अस्मदीया संस्कृत भाषा। अवगतं मया यत् किं सन्देष्टुकामा भवति इति। प्रियदर्शकाः, अस्मदीय महनीय संस्कृत संसारे अनुरक्तेषु वैदेशिकजनेषु अस्ति एका विशिष्टा व्यक्तिः, या साकल्येन भारतीयताम् आत्मसात् कृत्य भारतमेव अधिवसति अपि। आम, संस्कृतेन सह भारतीय संस्कृतिम् अपि प्रसारयन्ति। नाम विशेषतः वाराणस्यां गुरुकुलम् अपि सञ्चालयन्ति राजते लूसी गेस्ट वर्या। अद्य एतस्याः एव विषये पुनः जानीमः एतेन प्रतिवेदन विशेषेण। वाराणसी नगर्याः संकीर्ण वीथिषु विलसति अद्भुता काचन सृष्टिः। कुतश्चित् सुस्वादु व्यञ्जनानां परिमलः आयाति, कुतश्चित् संगीतलहरीणाम् आवर्तनानि, कुतश्चित् च ज्ञानगङ्गायाः कलकलधारा आविर्भवति। भारतस्य वैदिक संस्कृतिं प्रति अनुरक्तिः किल लूसी गेस्ट महोदयां कतिपय दशाब्दपूर्वं लण्डनतः वाराणसीं प्रति आकृष्य आनीतवती। अत्र च गङ्गातटे प्रस्थापितं तया निर्धन बालकानां कृते गुरुकुलम्। गुरुकुले अस्मिन् अध्याप्यन्ते व्याकरण वेदपाठ शास्त्रादि विषयाः। अस्मिन् काले 40 बालकाः अत्रैव अध्ययनं कुर्वन्ति। 8 वर्षतः 20 वर्षपर्यन्तम् अत्रैव पठितुं शक्यते। वेदाध्ययनम् एवं व्याकरणस्य अध्ययनं, ज्योतिष इत्यादयः अध्ययनम् अत्रैव चलति। न केवलं शास्त्राणि, अत्र तु बालाः योग शिक्षामपि गृह्णन्ति। विविधासु राष्ट्रिय अन्ताराष्ट्रिय स्पर्धासु अत्रत्य बालैः पारितोषिकाणि अपि उपार्जितानि। भारतस्य शास्त्रीय शिक्षण पद्धतेरेव चमत्कृतिरेषा यत् किञ्चित्कालिक प्रशिक्षणानुपदमेव अत्रत्येषु मन्दमति बालेषु अपि अपूर्व परिवर्तनमिव अनुभूयते। अहं दृष्टवती यत् देवाङ्गानां कृते अतिलाभोऽपि भवति। एवम् ऑटिज्म कृते एवं डाउन सिंड्रोम कृते सामान्य दिव्याङ्गस्य कृते अतिलाभो भवति। एवं बुद्धौ विकासो भवति। यदि पूर्वं क्रोधो अभवत् एवं सम्यक् रूपेण अध्ययनं कर्तुं न शक्यते, एवम् अपि तस्मात् पश्चात् योगं कृत्वा प्राणायामं कृत्वा वेदस्य अध्ययनं कृत्वा
अतिविकासो भवति। अतिसीमित संसाधनैः सञ्चाल्यमानेऽस्मिन् गुरुकुले निश्शेषापि व्यवस्था आचार्यैः विद्यार्थिभिश्च सम्भूय विधीयते। स्वच्छतातः आरभ्य पाचन व्यवस्थादि सकलकृत्यं तैरेव निभाल्यते। अत्र सर्वे एते बटुकाः भारतवर्षतः आगमिष्यन्ति पाठनार्थं। तस्मिन् वयं सर्वे फेसबुक माध्यमेन वाट्सप् माध्यमेन तस्य संस्कृतस्य प्रचारप्रसारमपि कुर्मः। वैदिकजीवनशैल्या प्रभाविताः नाना जनाः विदेशेभ्योऽपि अत्र आयान्ति, लाभान्विताश्च भवन्ति। Hi, my name's Marie Lorenzo and I'm from America. I live in Connecticut and I've become interested in India, started 3 years ago, but I met Lucy 1 year ago and she told me about her school and the boys and what they're learning here, the Brahmachari, and I pledged to support her. I think it's a great mission. कयाचित् विदेशीनार्या सञ्चाल्यमानम् एतद् गुरुकुलम् भारतस्य अद्भुत वैदिक परम्परायाः तस्यां च निहितायाः वसुधैव कुटुम्बकम् इति भावनायाश्च सजीव प्रतीकमिव प्रतिभाति। वार्तावलीवृत्तं डीडी न्यूज़। सम्यक्। संस्कृतेः संस्कृतपरम्परानुसारी प्रसारः नूनं श्लाघनीयः। उचितम् एतत्। परं कदाचित् संस्कृतेः ससंस्कृतसम्प्रसारः दैवगत्या नापि भवति चेत् तदपि तद् अवरं न इति अहं परिभावयामि। किमर्थम् आकलनम् एतत् नारायणदत्त? अपि संस्कृतेः अथवा संस्कृतस्य प्रसारे यस्य कस्यचित् साक्षात् संस्कृतविरहिता वा भवता संकेत्यते? आम्, सम्यक् अनुमिनोति अपि भवति। दर्शकाः आगतिकगत्या सनातनसंस्कृतेः ससंस्कृतसम्प्रसारः अपि प्रशंसनीयः एव अस्माभिः। एतदेव उद्दिश्य आङ्ग्लभाषया कृतं साक्षात्काराङ्कनम् अद्य प्रस्तुमः वयम्। तदर्थम् आहूतः अस्ति अद्य आधुनिक प्रविधि गणितादि शास्त्रपारङ्गतः भारतीय खगोल विज्ञानविज्ञः गभीरः शोधकर्म प्रवीणः च प्रोफेसर MS श्रीरामवर्यः। अद्य वार्तावल्याः विशेष संवादक्रमे अस्माभिः साकम् अस्ति भारतीय गणित खगोल शास्त्रयोः विशारदः प्रोफेसर KV शर्मा रिसर्च फाउंडेशन चेन्नई इत्यत्र अध्यक्षः प्रोफेसर MS श्रीरामवर्यः। महोदय, अत्र भवतां स्वागतम् अस्ति। धन्यवादाः। महोदय, भवान् विगत 25 वर्षेभ्यः भारतीय खगोलशास्त्रस्य भारतीय गणितस्य क्षेत्रे च कार्यरतः अस्ति। भवता भारतीय गणितं खगोलशास्त्रं चाधिकृत्य विभिन्नानि शोधपत्राणि पुस्तकानि च विलिखितानि। वर्तमान समये एतेषां महत्वविषये अस्मद्दर्शकान् बोधयतु। See, much of mathematics as taught in schools, say up to 10th or 11th standard, is of Indian origin. So that is, for instance, decimal place value system, arithmetic, and algebra originated in India. Geometry also developed in India independently of the Greek tradition. See, for instance, the so-called Pythagoras theorem, the first clear statement is to be found in Bauddhayana Silpa Sutra, dated about 8th century BC. See, it is true that Egyptians knew about it. Certainly, Babylonians also knew about it. There are Pythagorean triplets and all that. So they are mentioned there. They are aware of it. But the first clear statement, statement in a text or any other source, is to be found in Bauddhayana Silpa Sutra. Similarly, the trigonometry in India had its own flavor. It is true that Greeks had trigonometrical ideas, and probably some things were borrowed from them in India. But the way the Indians formulated trigonometry
using half chord, ardhaja and all that. It is distinctive and it is the closest to the modern formulation. So trigonometry also is, as practiced in the modern form, has a lot of Indian connection. Similarly, the calculus ideas originated in India. Say, for instance, the differentiation of sine and cosine functions is necessary in astronomical applications. So that was said. Then integration methods, some specific small things only, like measurement of finding the area of a sphere. So an integration method has been clearly explained by Bhaskaracharya. महोदय, अन्यासां सभ्यतानां तुलनायां भारतीय विज्ञानस्य किं हि विशिष्टतत्वं यत् अन्योन्य विज्ञानतत्त्वानि अतिशेते? Yes, Indian sciences have a distinctive character. Most of them are in sutra format. The rules are formulated, and you have to learn the rules first. See, for instance, this is true in the grammar of Panini. So there are rules for generating words. So similarly, in Ashtadhyayi, in Pingala's Chandas Sutra, rules for meters, prosody, okay, they are given. So the same kind of thing is followed in Indian mathematics and astronomy. Rules are, formulated for finding mathematical quantities or astronomical quantities, how to find them out. You see, sutras are given. Later, the explanations are to be given by the teachers or in the commentaries or what are known as, vasanas and bhashyas and so on. उपनिवेशी शिक्षा द्वारा अस्माकं विभिन्न शास्त्राणां शिक्षण पद्धतौ परिवर्तनानि जातानि. कथं विद्यालयस्तरीयायां शिक्षण पद्धतौ भारतीय खगोलशास्त्रस्य, भारतीय विज्ञानस्य, भारतीय गणितस्य च सिद्धान्तानां समन्वयनं भवितुम् अर्हति? I have given a large number of talks to various kinds of people on Indian astronomy and mathematics. The first reaction of most people, starting from school students, college students, lecturers, professors, even research personnel, is that, we didn't know that at all, that all these things are contained in Indian texts. So that is a very important thing which has to be emphasized. Mathematics, up to some 10th, 11th level, much of it is of Indian origin. But this is not recognized. So that recognition should be there, that it is of Indian origin. So this should be pointed out to the students. Do we change the whole thing and, do it from an Indian perspective, or do we retain it, the present thing, and then put, supplements, we are doing this Indian mathematics and all that, you see. See, that is a big question. Lot of discussions are going on. There are a lot of committees are there. Union government is, trying quite a lot, about these things. So work is going on. Important thing is it should not be burdensome to the students. So regarding astronomy, see, astronomical concepts are used, Indian astronomical concepts are used by the society throughout India. You see, they are already using it. See, like, what is Ram Navami? What does it mean? It is considered as, Chaitra Shukla Navami. Okay? Or Ganesh Chaturthi. So it is Bhadrapada Shukla Chaturthi. What does it mean? You see? So you have to know what is the meaning of that. So you have to know about Indian calendar. Okay? It's not too difficult. After some class 9 or 10 and all that, these can be very easily, it can be incorporated. What is Indian calendar? How did they view the motion of the sun and the moon and the planets and the stars? See, all these things should be done quite qualitatively first, and at an advanced stage, you can even introduce, calculations, how to do. They are quite simple calculations, see. So how to calculate the Tithi, Nakshatra, and other. So the Indian astronomical concepts should be explained in, school so that they understand what they are following already. महोदय, भवान् केरलस्य खगोल गणित शास्त्रयोः परम्परायाः ग्रन्थान् आधृत्य शोधकार्यं कृतवान्. एतस्याः परम्परायाः विषये अस्मद्दर्शकान् बोधयतु. Yeah, Kerala had advanced developments took place in Kerala from 14th century onwards. Why in Kerala? Probably because it is somewhat isolated and, too much of warfare and disturbance which was there in other parts of India were not there. But I should emphasize that Kerala tradition is a continuation of Indian tradition. Okay?
So Bhaskara was there, Bhaskaracharya in 12th century. So then Narayana Pandita was there in the 13th century. And then Kerala, more developments took place in the ideas of calculus and all that. As I told you, calculus ideas were already there in India, but here more things were added, okay? Like infinite series for sine function, cosine function, and more importantly, infinite series for pi. Recently, there was a lecture by Professor Manjul Bhargava, the Fields Medalist of Indian origin. So he told that the exact value of pi, the correct expression, was given by Indians first by the Kerala School of Mathematics. This is now somewhat well known, okay, Kerala School of Mathematics, but astronomy, people don't know the Kerala contribution. There were large, very, very significant developments by Kerala astronomers, okay, who are, for instance, Nilakanta Somayaji, in a text called Tantra Sangraha, composed in 1500 CE, okay, so that is 522 years back, said that planets move around the sun and sun itself moves around the earth. So it is not fully heliocentric system. It is what is called as the Tycho Brahe model, which came in 1580. So Nilakanta Somayaji has given this model even before Copernicus and certainly before Tycho Brahe, because they were always talking of geocentric framework only. So that is nothing wrong. As far as calculations are concerned, geocentric framework is perfectly fine. So he's saying planets are going around the sun and sun goes around the earth. But what is very important is that he made a very important change. Say for Mercury and Venus, that is Buddha and Shukra, he made some change in the calculation, you see, which is even Copernicus missed. Only Kepler realized more than a century later, you see. So that was recognized for the first time by Indian, that is Nilakanta Somayaji, that how to write the corrections for Buddha and Shukra. You see, he did that in his, planetary model. महोदय, वार्तावली परिवारस्य पक्षतः अहं भवद्भ्यः धन्यवाचांसि विज्ञापयामि यत् भवन्तः संवादसाधनेन अस्मान् अनुगृहीतवन्तः। धन्यवादः। शोभनम्। अधुना गीतानुवादस्पर्धायै शुद्धगेयानुवादानां प्रेषणाय स्मारणपरः एषः क्रमः। तदर्थं गीतमेतत् सर्वैः स्मृतमेव स्यात्। तू कहाँ ये बता इस नशीली रात में माने ना मेरा दिल दीवाना, अरे माने ना मेरा दिल दीवाना। दर्शकाः दिनद्वयाभ्यन्तरे गीतमेतत् अनूद्य ddnews4sanskrit@gmail.com इत्यत्र प्रेषयन्तु भवन्तः। ततः अग्रिमे अंके स्पर्धा परिणामः उद्घोषयिष्यते इति तु परिचितस्पर्धाः स्पर्धाप्रतिभागिनः भवन्तः जानीयुः एव। दर्शकाः प्राक्तनाङ्कान् वीक्ष्य भवद्भिः प्रेषितानि प्रतिस्पन्दनानि प्राप्यन्ते एव अस्माभिः। वस्तुतः तद्द्वारा एव विशेषतः वयं प्रेरिताः भवामः। प्रतिस्पन्दन प्रेषणेन स्पन्दिताः वयं, परम् अधुना एतं वार्तावल्यङ्कं समापयामः इति सविनयं विनिवेदयामः। परम् एतदङ्क समापनं हि विशिष्टम् इति नूनं सुनिश्चितं कृत्वा गन्तुकामाः वयम्। सत्यं। प्रिय दर्शकाः, श्रीलङ्कादेशीय गायिकया मनिके मगे हिते इति एतत् प्रसिद्धिं गतं गीतम् अनूद्य संस्कृतमित्रेण श्रीहरिगोकर्णकरवर्येण यत् आयासितं संस्कृतप्रसारार्थं यत्र च राधिका केवलाभ्यां सुमधुरतया गीतम् अपि तदेव भावप्रधानपरं संस्कृतानुवादक कर्म अद्य श्रावयामः सर्वान् वयम्। शृण्वन्तु मनसि मे नाथं गतं संस्कृत संगीत वैभवं भवन्तः इति विनिवेदयन्तः सम्प्रसारयामः पुनर्नमो नमः वयम्। मनसि मे नाथं गते मृदु निद्र विजाते खलु एहि प्रिय मेरा जन्नके त्वया सहायतस्ततो यामि ब्रह्मामि मा सुममि वरे अवसिवा प्रेमिकाहं प्रिया रतिनारी सुरनारी सुकुमारी प्रियतमा सुममि वरे अवसिवा
मनसि मे नाथङ्गते तवापि मनसि ममापि मनसि जाने विशुद्ध प्रेम रे अतो हि मम नयनयोः तव मुखस्य हासो रे एवमेव मे चास्ति दशा दशसु दिक्षु वीक्ष्य सदा न सा कला न तज्ज्ञानं न किञ्च स्मराम्यधुना मदन शरहतो हृदये सन्निहिते हो वरस्तपति तनु गात्री मदन इहानिशन् माम् मनसि मे नाथङ्गते मृदु निद्र विजाते एहि खलु एहि प्रिय मे राजन्नाके त्वया सहायितस्ततो यामि ब्रह्मामि स्वप्ने मे मिलसि मां जगतोऽखिलाधरसि माम् उदयनोऽहं प्रियतमे प्रतिवचनं देहि मे हृदयं मे अनुसृतं सर्वमेव अनुगतं त्वां विना मे जीवनं भविष्यति निरर्थकम् यदि शकुन्तलासि त्वं दुष्यन्तोऽहं वरं विस्मृतनिमिषेण चक्षुषा त्वां वीक्षेऽहम् मनसि मे नाथङ्गते मृदु निद्र विजाते एहि खलु एहि प्रिय मे राजन्नाके त्वया सहायितस्ततो यामि ब्रह्मामि मा सुमविवरे अवसिवा प्रेमिकाहं प्रिया रतिनारी सुरनारी सुकुमारी प्रियतमा सुमविवरे अवसिवा प्रेमिकाहं प्रिया रतिनारी सुरनारी सुकुमारी प्रियतमा मनसि मे